ॐ श्रीगुरुभ्यो नमः हरिः ॐ आगमार्थं तु देवानां गमनार्थं तु रक्षतां गुरुघण्टार्वन्नित्यं देवताह्वाललाञ्छनम् एष रक्षो हरश्रीमान्तर्वासविनाशनः अनेन घण्टामभ्यर्थमारजेत्ता मनोहरं देहो देवालयः प्रोक्तो जीवो देवः त्यजेर्ज्ञाननिर्मार्जं सोऽहं भावेन पूजयेत् उत्तप्तो जलकान्तनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विलसते स्तम्भैश्च हिमेषुभैः द्वारीश्चामररत्नाझक्षते शोभामहीमण्डितेः तत्राग्निरविचित्रशङ्खधवले प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपयुते ज्येष्ठसोपानकैः नानारत्नविलम्बितैश्चकलैरत्यन्तशोभावकं माणिक्योज्ज्वलदीपदीप्तिरचिते लक्ष्मीविलासात्मनं ध्यायेन्मण्डपमर्तनेषु कलशे एवविधं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ॐ पूर्वद्वारे द्वारश्रीर्महाधात्रैर्मभिधात्रैर्मः दक्षिणद्वारे द्वारश्रीर्वा चन्दार्वा प्रसन्नार्वः पश्चिमद्वारे द्वारश्रीर्वा जजार्वा जजार्वः उत्तरद्वारे द्वारश्रीर्वा शङ्खनिधजैर्वः पुष्पनिधजैर्वः द्वारपालकपूजां समर्पयामि। ॐ ह्रीं परमात्माद्यशेरगुरुपारम्पर्यक्रमेण स्वगुरुमातां पुनः यावत्तावत् प्रणौमि आसमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासरानवः प्रत्युत्वया धृतालोका देवित्वमष्टुनाथता पञ्चधारयमान् देवी पवित्रं गुरुडासनं कूर्मासनाजलवः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्धुर्वाचना तीक्ष्णनवष्ट्रमः आकाजा कल्पान्तधानोपव भैरवाय नमस्तुभ्यमरुद्यां धातुमर्हसि अपक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्म समारभे। ॐ क्षं रं लं यं अस्त्राय भट ॐ गुङ्गुरुभ्यो नमः गङ्गणप्रदे मातं दुर्गाजीमाक्षं क्षेत्रपालान्मसं सरस्वतीमां परमात्मने मा प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामि योगः। ॐ भूः ॐ भुवः ॐ सुवः महः वञ्जनः तपः ॐ सत्यम्। ॐ आपो ज्योतिरसोपदं ब्रह्मभूर्भुवस्वरों ॐ नमो नारायणाय। गङ्गाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगङ्गे श्रीभागीरथी तच्छञ्जोराप्रणीभय गातुं जिज्ञाजा गातुं यज्ञप्रतिगरीवे स्वस्तिरस्वनः स्वस्तिं मानुषेभ्यः ऊर्ध्वन्यगातुभयशनं छन्दोऽस्तुद्विपदे एषुपदे ॐ शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु कलशार्चनं करिष्ये। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्योर्माध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नृषीभव थम् अमृतीभव शङ्खं चन्द्रार्कदैवत्यं मध्ये मृणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्न शङ्खफलोर्यात् पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्न शङ्खफलोर्यात् पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्न शङ्खफलोर्यात्। शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्धस्थिरः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्थितं भावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत्। आत्मने नमः अन्तरात्म परमात्मने नमः गन्धपुष्पाक्षतधूपदीपनैवेद्य नमस्कारात् पूजा समर्पयामि। भो दीपदे विरूपस्त्वं कर्मसाक्षी विघ्नकृत यावत् कर्म समाप्ति स्यात् तावत् त्वं सुष्ठुरो भव। दीपाधारयन्त्राय नमः महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि। करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा नश्चिन्वन्नोतिभिस्सीर्धादनम् ॐ भूर्भुवस्वरों श्रीमन्महागणाधीशम् आवाहयामि। आवाहित महागणपतये नमः। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः जगन्नकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। महागणपतये नमः ध्यानम् आवाहनं पाद्यम् अर्घ्यम् आचमनीं स्नानमस्तनोधूपमाघ्रापयामि। वनस्पतिरसोत्पन्नगन्धाढ्यो धूपोत्तमाग्नेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। साध्यं त्रिपत्नयुक्तं बन्धेनायोजितं प्रजादीपं ग्रहाणदेवेशा त्रैलोक्यर्विरावः दीपं दर्शयामि नैवेद्यार्थे। विश्वामित्रऋषिः गायत्री छन्दस्विना देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् अमृती भव। सत्यं त्वर्तेन परिषिञ्चामि। महागणपतये नमः नैवेद्यार्थे इदं कदलीफलं महानैवेद्यं निवेदयामि। अमृतमस्तु अमृतोपस्त्रमसि स्वाहा। ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा दहनाय स्वाहा अपानाय स्वाहा ॐ ब्रह्मणे स्वाहा।
कृपया परिरक्षितामध्ये विद्यामृतपानीं समर्पयामि। महागणपतये नमः समर्पिता कदलीफलन्दमहानैवेद्यं विसर्जयामि। तृप्तिरस्तु। नीराजनार्थे पुष्पाक्षतां समर्पयामि। सकलाराधने स्वस्तिमस्तु। क्षेत्रस्याधिपतिं प्रार्थयेत्। ओम क्षेत्रस्य पतिनाभयगं हितेन विजामसे कामश्वं पोषयत्नासुरो वृणादिषे क्षेत्रपालाय नमः। वास्तो अष्पदे प्रतिजानी ह्यस्मान् स्वावेशो अनमीवो भवानः यत्ते महे प्रतिदन्नो जुहस्वहन्न एर्षिपदे शून्यसुपदे अमीवः वास्तो अष्पदे विश्वारूपाण्यापिशन् सखा आसुषेभैरिणः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि। हिरण्यगर्भः समवृत्राग्रे भूतस्य नादः पतिरेक आसीत् तदाधारपृथिवीं जापदेवाङ्गस्नीदेवाजभिषाविधेव सुवर्णपुष्पदक्षिणां समर्पयामि। ओम सुमुखश्चैकरन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशीतानि नामानि पुडेष्वयादपि विद्यारम्भे विवाहेषु प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य विनायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे। ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः भूकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्टिसंवत्सराणां मध्ये क्रोधिनामवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे कृष्णपक्षेऽद्य पञ्चम्यां तिथौ वासरस्तु मंदवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायां एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्तदुरितक्षेद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीं च मनुष्ये द्विजन्म विशेषं प्राप्तवतोः। नरेश बाबुनामधेयस्य ज्येष्ठानक्षत्रे जातस्य बडिगेर शिवानन्दाचार्य नामधेयस्य हस्तानक्षत्रे जातस्य विनयानां याः रोहिणी नक्षत्रे जाता याः उमेश नामधेयस्य रोहिणी नक्षत्रे जातस्य उमेश नामधेयस्य कृत्तिका नक्षत्रे जातस्य नागप्रियानां याः चित्ता नक्षत्रे जाता याः श्रद्धा नाम्न्याः श्रवणा नक्षत्रे जाता याः मंजुलानां याः पूर्वाभृकुनी नक्षत्रे जाता याः दिनेश नामधेयस्य मृगधरा नक्षत्रे जातस्य विष्णुप्रकाशशर्मणः विशाखा नक्षत्रे जातस्य सुरेश नामधेयस्य श्रवणा नक्षत्रे जातस्य अनूप नामधेयस्य मघा नक्षत्रे जातस्य मणिबसवय्य नामधेयस्य मघा नक्षत्रे जातस्य यशस्विनां याः मूला नक्षत्रे जाता याः शेखर नामधेयस्य श्रवणा नक्षत्रे जातस्य रुद्रमुनिस्वामी नामधेयस्य स्वाति नक्षत्रे जातस्य दाक्षायणी नाम याः पूर्वाभाद्रा नक्षत्रे जाता याः युक्तानां याः ज्येष्ठा नक्षत्रे जाता याः वेंकटेश नामधेयस्य कृत्तिका नक्षत्रे जातस्य राजेश कुमार नामधेयस्य चित्ता नक्षत्रे जातस्य प्रकाश कांचन नामधेयस्य हस्ता नक्षत्रे जातस्य सचिन मौर्य नाम्न्याः पूर्वाभाद्रा नक्षत्रे जाता याः लोकेश नामधेयस्य अश्विनी नक्षत्रे जातस्य राजशेखर दलमायि नामधेयस्य कृत्तिका नक्षत्रे जातस्य मंजू नामधेयस्य अश्विनी नक्षत्रे जातस्य रविकुमार शेट्टी नामधेयस्य मूला नक्षत्रे जातस्य घनश्याम पडियार नामधेयस्य मघा नक्षत्रे जातस्य समर्थ नामधेयस्य चित्ता नक्षत्रे जातस्य रूपेश नामधेयस्य स्वाति नक्षत्रे जातस्य सुनीता नाम्न्याः रेवती नक्षत्रे जाता याः नागदर्शन नामधेयस्य पुराषाढा नक्षत्रे जातस्य राजेन्द्र प्रसाद हुंगल नामधेयस्य श्रवणा नक्षत्रे जातस्य सुशीलानां याः शतभिषा नक्षत्रे जाता याः गुरुमाळम्मानां याः धनिष्ठा नक्षत्रे जाता याः संतोष आचार्य नामधेयस्य आश्लेषा नक्षत्रे जातस्य आदर्श नामधेयस्य मघा नक्षत्रे जातस्य दानेश पत्तार नामधेयस्य मृगशिरा नक्षत्रे जातस्य हरीश नामधेयस्य अश्विनी नक्षत्रे जातस्य विश्वास नामधेयस्य रोहिणी नक्षत्रे जातस्य कृष्ण नामधेयस्य पनोसो नक्षत्रे जातस्य महेश नामधेयस्य स्वाति नक्षत्रे जातस्य श्रीनिवास नामधेयस्य उत्तराभृकुनी नक्षत्रे जातस्य सुरेश झत्सी नामधेयस्य शतभिषा नक्षत्रे जातस्य नरसिंहनायक नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य संकेत शेट्टी नामधेयस्य पूर्वाभृकुनी नक्षत्रे जातस्य महादेव प्रभु नामधेयस्य उत्तराभृकुनी नक्षत्रे जातस्य सौम्यानां याः आर्द्रा नक्षत्रे जाता याः
आर्द्रा नक्षत्रे जाता जः चन्द्रशेखरनामधेयस्य स्वाति नक्षत्रे जातस्य दत्तात्रेय नाडिगेर नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य गोपी नामधेयस्य धनिष्ठा नक्षत्रे जातस्य सौम्या नाम्न्याः हस्ता नक्षत्रे जाता जः पवन कुमार नामधेयस्य रेवती नक्षत्रे जातस्य प्रदीप नामधेयस्य रोहिणी नक्षत्रे जातस्य किरण मरलिंगण्ण नामधेयस्य मृगशरा नक्षत्रे जातस्य तन्मयी नाम्न्याः रोहिणी नक्षत्रे जाता जः स्वस्तिक संतोष शेट्टी नामधेयस्य मृगशिरा नक्षत्रे जातस्य रुद्रेश नामधेयस्य रोहिणी नक्षत्रे जातस्य यल्लप्प करड्डि नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य अखिलेश नामधेयस्य धनिष्ठा नक्षत्रे जातस्य यशोधर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य मृत्युंजय शिवाचार्य नामधेयस्य मघा नक्षत्रे जातस्य अभिष नामधेयस्य मनसो नक्षत्रे जातस्य अश्वत्थ नामधेयस्य अस्मै नक्षत्रे जातस्य निखिता चौगले नामधेयस्य चित्ता नक्षत्रे जातस्य तीर्थप्रसाद नामधेयस्य भ्यागा नक्षत्रे जातस्य संजना नाम्न्याः पूर्वाभाद्रा नक्षत्रे जातस्य श्रीनाथ नामधेयस्य शतभिषा नक्षत्रे जातस्य गिरीश नामधेयस्य धनिष्ठा नक्षत्रे जातस्य मनु नामधेयस्य मघा नक्षत्रे जातस्य मुनिराज नामधेयस्य मघा नक्षत्रे जातस्य शिवकुमार नामधेयस्य चित्ता नक्षत्रे जातस्य शिवराज नामधेयस्य हस्ता नक्षत्रे जातस्य मनीष नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य कल्याण स्वामीति नामधेयस्य अश्विनी नक्षत्रे जातस्य रजतगिरि नामधेयस्य चित्ता नक्षत्रे जातस्य मनोहर नामधेयस्य अश्विनी नक्षत्रे जातस्य सत्यशान्ति यागमूर्ति नामधेयस्य उत्तराषाढ नक्षत्रे जातस्य प्रीतम नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य दिव्यश्रीनाम्न्याः रेवती नक्षत्रे जाता जः विजयकुमार नामधेयस्य कृत्तिका नक्षत्रे जातस्य हंसलेख नामधेयस्य पुष्या नक्षत्रे जातस्य पवन नायक नामधेयस्य आर्द्रा नक्षत्रे जातस्य गुज्जल श्रीनिवास नामधेयस्य मघा नक्षत्रे जातस्य भरत आराध्य नामधेयस्य मघा नक्षत्रे जातस्य कुट्टूरम्म नामधेय नाम्न्याः मनोसो नक्षत्रे जाता जः सागर नायक नामधेयस्य मघा नक्षत्रे जातस्य चांदनी नाम्न्याः रेवती नक्षत्रे जाता जः हरीश नामधेयस्य पुनर्वसु नक्षत्रे जातस्य पवन कुमार नामधेयस्य उत्तराषाढ नक्षत्रे जातस्य काळम्म हेमराज नामधेयस्य मृगशिरा नक्षत्रे जातस्य वर्षिणी नाम्न्याः रोहिणी नक्षत्रे जाता जः गगन नामधेयस्य कृत्तिका नक्षत्रे जातस्य सुप्रीत नामधेयस्य धनिष्ठा नक्षत्रे जातस्य हरीश कुंजत्तूरु नामधेयस्य अश्लेषा नक्षत्रे जातस्य देवराज नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य प्रकाश नामधेयस्य आर्द्रा नक्षत्रे जातस्य विजय नामधेयस्य पूर्वाषाढ नक्षत्रे जातस्य अर्चना नाम्न्याः पुनसो नक्षत्रे जाता जः सौम्या नाम्न्याः विशाखा नक्षत्रे जाता जः वरलक्ष्मी नाम्न्याः मूला नक्षत्रे जाता जः ईरप्य मंगलसूळि नामधेयस्य रोहिणी नक्षत्रे जातस्य भाग्यश्री महेश मुंडकोड नामधेयस्य स्वाति नक्षत्रे जातस्य महेश कुमार नामधेयस्य अश्विनी नक्षत्रे जातस्य लक्ष्मीकांत पाटील नामधेयस्य पूर्वाषाढ नक्षत्रे जातस्य नूतन प्रसाद नामधेयस्य विशाखा नक्षत्रे जातस्य पंचप्प पक्कीरण्णनवर नामधेयस्य पूर्वाषाढ नक्षत्रे जातस्य दयानंद नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य सविता भानवली नाम्न्याः ऋषिरा नक्षत्रे जाता जः वसन्तम्मा नाम्न्याः रोहिणी भरणी नक्षत्रे जाता जः धनञ्जय नामधेयस्य पूर्वाषाढ नक्षत्रे जातस्य भागीहल्ली नामधेयस्य रेवती नक्षत्रे जातस्य अक्षय नामधेयस्य कृत्तिका नक्षत्रे जातस्य स्वाति नाम्न्याः स्वाति नक्षत्रे जाता जः परवीना नाम्न्याः सुता नक्षत्रे जाता जः गौतम नामधेयस्य रेवती नक्षत्रे जातस्य आशा संतोष नामधेयस्य भरणी नक्षत्रे जातस्य वेंकटेश नामधेयस्य मृगशिरा नक्षत्रे जातस्य परशिव नामधेयस्य अश्विनी नक्षत्रे जातस्य सत्यप्प ईरप्प गुळबाळ नामधेयस्य शतभिषा नक्षत्रे जातस्य विद्यानंद नामधेयस्य रोहिणी नक्षत्रे जातस्य राजेन्द्र प्रसाद नामधेयस्य अश्विनी नक्षत्रे जातस्य अभिषेक नामधेयस्य रोहिणी नक्षत्रे जातस्य नागेन्द्र बाबु नामधेयस्य भरणी नक्षत्रे जातस्य विश्वनाथ नामधेयस्य विशाखा नक्षत्रे जातस्य त्रिवेणी आनंद नामधेयस्य चित्ता नक्षत्रे जातस्य चैत्रारानी नाम्न्याः अश्विनी नक्षत्रे जाता जः कल्लनगौड नामधेयस्य भरणी नक्षत्रे जातस्य हेमलता भूपाल नामधेयस्याम्न्याः मूला नक्षत्रे जाता जः वसन्तकुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य संगीता नाम्न्याः स्वाति नक्षत्रे जाता जः नव्या कामत् नामधेयस्य पूर्वाषाढ नक्षत्रे जातस्य रंजन नामधेयस्य रेवती नक्षत्रे जातस्य नागराज शर्मणः चित्ता नक्षत्रे जातस्य विजयकुमार नामधेयस्य स्वाति नक्षत्रे जातस्य प्रदीप नामधेयस्य रोहिणी नक्षत्रे जातस्य वीरेश नामधेयस्य भरणी नक्षत्रे जातस्य सुमाराव नामधेयस्य श्रवणा नक्षत्रे जातस्य पुरुम कुमार नामधेयस्य पुनोसो नक्षत्रे जातस्य सदाशिव नामधेयस्य मूला नक्षत्रे जातस्य मेघराज नायक नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य सत्यनारायण डांगे नामधेयस्य कृत्तिका नक्षत्रे जातस्य गौरव चक्रवर्ती नामधेयस्य उत्तराषाढ नक्षत्रे जातस्य
ममतानाम्याः उत्तराभाद्रानक्षत्रे जाता जाः मल्लेशनामधेयस्य वृषरानक्षत्रे जातस्य अनन्तनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य मार्ताण्डप्प बसवन्तप्प कट्टिनामधेयस्य अश्विनक्षत्रे जातस्य शिवराजनामधेयस्य स्थानक्षत्रे जातस्य हर्षितनामधेयस्य वृषरानक्षत्रे जातस्य आनन्दसोमपातलमारनामधेयस्य कृत्तिकानक्षत्रे जातस्य अश्विनाम्याः पूर्वाषाढानक्षत्रे जाता जाः मञ्जूनामधेयस्य स्थानक्षत्रे जातस्य दिनेशकामत्नामधेयस्य शतभिषानक्षत्रे जातस्य निरञ्जन्नामधेयस्य रोहिणीनक्षत्रे जातस्य शिवानन्दप्पनामधेयस्य किशोरकुमारनामधेयस्य श्रवणानक्षत्रे जातस्य बसवराजप्पनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य रोहित कुमटूर्नामधेयस्य कुमटार्नामधेयस्य भरणीनक्षत्रे जातस्य बालराजनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य गोकुलनायकनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य मंजुनाथ बडकुरिनामधेयस्य रोहिणीनक्षत्रे जातस्य आरतीराम्याः अश्विनक्षत्रे जाता जाः रमेशनामधेयस्य वृषरानक्षत्रे जातस्य आशा हुल्ला नाम्याः उत्तराभाद्रानक्षत्रे जाता जाः सुधाकर नायरनामधेयस्य उत्तराषाढानक्षत्रे जातस्य नवीन कुमारनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य रेखा नागेन्द्रनामधेयस्य शतभिषानक्षत्रे जातस्य रोहिताश्वनामधेयस्य भरणीनक्षत्रे जातस्य विनकाराध्यनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य ममतानाम्याः मखानक्षत्रे जाता जाः राघवेन्द्रनामधेयस्य पुष्यानक्षत्रे जातस्य धन्यश्रीनाम्याः उत्तराभाद्रानक्षत्रे जाता जाः रघुवीर नायकनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य वसन्तकुमारनामधेयस्य रोहिणीनक्षत्रे जातस्य सुनीता अमीन नामधेयस्य धनिष्ठानक्षत्रे जाता जाः प्रकाशनामधेयस्य रुद्रानक्षत्रे जातस्य सतीशनामधेयस्य आश्लेषानक्षत्रे जातस्य उपेन्द्रकुमारनामधेयस्य कृत्तिकानक्षत्रे जातस्य नीलेशनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य निशान्तनामधेयस्य पूर्वाफल्गुनीनक्षत्रे जातस्य राजेश आचार्यनामधेयस्य उत्तराषाढानक्षत्रे जातस्य सुमा मनुकुमारनामधेयस्य शतभिषानक्षत्रे जातस्य भव्यानाम्याः पूर्वाषाढानक्षत्रे जाता जाः भरत के नामधेयस्य रोहिणीनक्षत्रे जातस्य राघवे नागराज महेश महाशेट्टिनामधेयस्य अनुराधानक्षत्रे जातस्य मल्लिकार्जुनय्य श्याम गुरुस्थलमठनामधेयस्य भरणीनक्षत्रे जातस्य जयशीलानाम्याः रेवतीनक्षत्रे जाता जाः विनुतानाम्याः शतभिषानक्षत्रे जाता जाः अमिन्नामधेयस्य ज्येष्ठानक्षत्रे जातस्य मंजुनाथनामधेयस्य मखानक्षत्रे जातस्य महान्तय्य गणिगय्य अदरकट्टिनामधेयस्य रोहिणीनक्षत्रे जातस्य सुसद यल गौडनामधेयस्य शतभिषानक्षत्रे जातस्य कुमारी लता नाम्याः आर्द्रानक्षत्रे जाता जाः आनन्दनामधेयस्य कृत्तिकानक्षत्रे जातस्य स्वामीनाम्याः नामधेयस्य स्वातीनक्षत्रे जातस्य लोकेश नामधेयस्य भरणीनक्षत्रे जातस्य हरीश नामधेयस्य वनोसोनक्षत्रे जातस्य विनोजिनामधेयस्य बुलानक्षत्रे जातस्य अभिषेक नामधेयस्य भरणीनक्षत्रे जातस्य मंदना नाम्याः रोहिणीनक्षत्रे जातस्य सिद्धारूढनामधेयस्य बुलानक्षत्रे जातस्य कृष्णशेट्टिनामधेयस्य मघानक्षत्रे जातस्य अश्वत्थनारायणनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य भेनकराजनामधेयस्य जीवनकुमारनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य गंगाधरनामधेयस्य उत्तराषाढानक्षत्रे जातस्य प्रेरणा नाम्याः हस्तानक्षत्रे जाता जाः ऋद्विक राजन यादव नामधेयस्य स्वातीनक्षत्रे जातस्य विशालाक्षीनामधेयस्य रोहिणीनक्षत्रे जातस्य माणिकनामधेयस्य हस्तानक्षत्रे जातस्य वेङ्कटेशनामधेयस्य वृषरानक्षत्रे जातस्य महालक्ष्मी अनन्तशर्मणः अनन्तभट्टनामधेयस्य अनुराधानक्षत्रे जातस्य शशिकलानाम्याः पूर्वाभाद्रानक्षत्रे जातस्य मन्वितनामधेयस्य पूर्वाफल्गुनीनक्षत्रे जातस्य तिप्पेश अज्जप्प यडगोडिनामधेयस्य अश्विनक्षत्रे जातस्य किरण् हिङ्गवल्लिनामधेयस्य धनिष्ठानक्षत्रे जातस्य मीनानाम्याः मखानक्षत्रे जाता जाः राकेश नामधेयस्य चित्तानक्षत्रे जातस्य वेङ्कटेशकुमारनामधेयस्य शतभिषानक्षत्रे जातस्य गोविन्दबाबुनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य नागराजनामधेयस्य कृत्तिकानक्षत्रे जातस्य तीर्थरामनामधेयस्य विशाखानक्षत्रे जातस्य शिवरुद्रनामधेयस्य अश्विनक्षत्रे जातस्य अनिलबाबुनामधेयस्य आश्लेषानक्षत्रे जातस्य नागेश नामधेयस्य अनुराधानक्षत्रे जातस्य ध्रुविताचार्यनाम्याः उत्तराभाद्रानक्षत्रे जाता जाः सागरनामधेयस्य शतभिषानक्षत्रे जातस्य नागराजशेट्टिनामधेयस्य ज्येष्ठानक्षत्रे जातस्य लोकेश नामधेयस्य भरणीनक्षत्रे जातस्य तिप्पण्ण अंगडिनामधेयस्य अनुराधानक्षत्रे जातस्य आशा के नाम्याः पूर्वाफल्गुनीनक्षत्रे जाता जाः उमेश औरुद्धकरनामधेयस्य भरणीनक्षत्रे जातस्य सुन्दरनामधेयस्य रोहिणीनक्षत्रे जातस्य अमरेशस्वामिनामधेयस्य कृत्तिकानक्षत्रे जातस्य नेहानाम्याः अनुराधानक्षत्रे जाता जाः शङ्करगौडनामधेयस्य पुष्यानक्षत्रे जातस्य गीता कृतकोटिनामधेयाः गिरीशकृतकोटिनामधेयस्य अश्विनक्षत्रे जातस्य एकनाथनामधेयस्य कृत्तिकानक्षत्रे जातस्य वैभवकुमारनामधेयस्य रोहिणीनक्षत्रे जातस्य नेसरानाम्याः श्रवणानक्षत्रे जाता जाः परिणीतानाम्याः स्थानक्षत्रे जाता जाः
मनु नामधेयस्य रेवती नक्षत्रेणास्य अशोक कुमार नामधेयस्य पूर्वाषाढ नक्षत्रेणास्य विघ्नेश नामधेयस्य दृष्टा नक्षत्रेणास्य नित्यानंदमूर्ति नामधेयस्य अनुराधा नक्षत्रेणास्य नागरत्न जबूरमठ नामधेयस्य मूला नक्षत्रेणास्य शशिकांत गडाडि नामधेयस्य अश्विनी नक्षत्रेणास्य प्रमीळा नाम्न्याः आश्लेषा नक्षत्रेणाताजः सतीश नामधेयस्य आर्द्रा नक्षत्रेणास्य सुब्रह्मण्य नामधेयस्य ज्येष्ठा नक्षत्रेणास्य जीवज्योति नाम्न्याः श्रवणा नक्षत्रेणाताजः आशा नाम्न्याः कृतिका नक्षत्रेणाताजः यदुवीर आर्राय नामधेयस्य ज्येष्ठा नक्षत्रेणास्य श्रीधर नामधेयस्य मृगशिरा नक्षत्रेणातस्य यशोधा नाम्न्याः ज्येष्ठा नक्षत्रेणाताजः भावना नाम्न्याः उत्तराषाढा नक्षत्रेणाताजः सतीश नामधेयस्य हस्ता नक्षत्रेणातस्य बसवराज दलाल नामधेयस्य रोहिणी नक्षत्रेणातस्य नारायण साई शंकर नामधेयस्य अश्विनी नक्षत्रेणातस्य वेंकटरामन नामधेयस्य मृगशिरा नक्षत्रेणातस्य योगीश नामधेयस्य मूला नक्षत्रेणातस्य सचिन नामधेयस्य उत्तराफल्गुनी नक्षत्रेणातस्य श्रीनिवास नामधेयस्य विशाखा नक्षत्रेणातस्य गुरु नामधेयस्य मघा नक्षत्रेणातस्य हरीश नामधेयस्य हरीश BR नामधेयस्य पुनर्सो नक्षत्रेणातस्य मोहन कुमार नामधेयस्य मघा नक्षत्रेणातस्य ऋत्विक गौड नामधेयस्य चित्ता नक्षत्रेणातस्य लक्ष्मम्मा नाम्न्याः पुनर्सो नक्षत्रेणाताजः प्रसाद गौड होसगोटर नामधेयस्य उत्तराषाढ नक्षत्रेणातस्य प्रतीक्षा नाम्न्याः मंगलचंद्र पंडरपुर नामधेयस्य स्वाति नक्षत्रेणातस्य शर्मिळा नाम्न्याः उत्तराभाद्रा नक्षत्रेणातस्य रतीश नामधेयस्य स्वाति नक्षत्रेणातस्य गंगाधर हेब्बाळ नामधेयस्य अश्विनी नक्षत्रेणातस्य हरीश नामधेयस्य यति नक्षत्रेणातस्य हर्षित नामधेयस्य पुष्या नक्षत्रेणातस्य श्यामकुमार नामधेयस्य शतभिषा नक्षत्रेणातस्य लक्ष्मी राहुल लोखंड नामधेयस्य उत्तराफल्गुनी नक्षत्रेणातस्य विजयलक्ष्मी नाम्न्याः रोहिणी नक्षत्रेणाताजः प्रवीण ममदापुर नामधेयस्य अनुराधा नक्षत्रेणातस्य सुंदर नायक नामधेयस्य हस्ता नक्षत्रेणातस्य विनुता शेट्टी नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य अनिता शेट्टी नाम्न्याः उत्तराभाद्रा नक्षत्रेणाताजः नलिनी शेट्टी नाम्न्याः आर्द्रा नक्षत्रेणाताजः लोहित गुंडार नामधेयस्य भरणी नक्षत्रेणातस्य रोजा नाम्न्याः कृतिका नक्षत्रेणाताजः भरतेश नामधेयस्य मूला नक्षत्रेणाताजः अनिता कृष्णमूर्ति नामधेयस्य चित्ता नक्षत्रेणातस्य लोकेश नामधेयस्य भरणी नक्षत्रेणातस्य सुनील बसवराज अंगडी नामधेयस्य उत्तराषाढ नक्षत्रेणातस्य मल्लिकार्जुन नामधेयस्य मघा नक्षत्रेणातस्य अद्या नाम्न्याः मघा नक्षत्रेणाताजः कृष्णप्रसाद नामधेयस्य हस्ता नक्षत्रेणातस्य नागराज मज्जिगुड्ड नामधेयस्य विशाखा नक्षत्रेणातस्य योगेश नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य तृप्ति D नाम्न्याः विशाखा नक्षत्रेणाताजः केशव आचार्य नामधेयस्य पुनर्सो नक्षत्रेणातस्य विद्या पञ्चेगौड नामधेयस्य नाम्न्याः रोहिणी नक्षत्रेणाताजः विश्वनाथ नामधेयस्य हस्ता नक्षत्रेणातस्य गणेश नामधेयस्य पुष्या नक्षत्रेणातस्य तनुश्री नाम्न्याः अनुराधा नक्षत्रेणाताजः मंजुनाथाचार्य नामधेयस्य मघा नक्षत्रेणातस्य प्रकाश नामधेयस्य पुष्या नक्षत्रेणातस्य नागराज नामधेयस्य अनुराधा नक्षत्रेणातस्य अनिल नामधेयस्य शतभिषा नक्षत्रेणातस्य रोहित नामधेयस्य स्वाति नक्षत्रेणातस्य शोभा राणी नाम्न्याः श्रवणा नक्षत्रेणाताजः अर्चना शिवानंद कोलवी नामधेयस्य पूर्वाफल्गुनी नक्षत्रेणातस्य शंकर शिवप्पा शिवल्ली नामधेयस्य मूला नक्षत्रेणातस्य नागजिष्णु नामधेयस्य उत्तराषाढ नक्षत्रेणातस्य महालिंगय्य नामधेयस्य मघा नक्षत्रेणातस्य श्रीगौरी नाम्न्याः पुनर्सो नक्षत्रेणाताजः महान्तेश नामधेयस्य पूर्वाफल्गुनी नक्षत्रेणातस्य तिरुमलेश नामधेयस्य विशाखा नक्षत्रेणातस्य अश्विनी कृष्णमूर्ति नामधेयस्य उत्तराषाढ नक्षत्रेणातस्य दिनेश नामधेयस्य पूर्वाषाढ नक्षत्रेणातस्य मंजुनाथ स्वामी नामधेयस्य श्लेषा नक्षत्रेणातस्य नम्रता नाम्न्याः श्री नक्षत्रेणाताजः योगेश नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य ई नारायणराव नामधेयस्य अनुराधा नक्षत्रेणातस्य करुणाकर शेट्टिगार नामधेयस्य हस्ता नक्षत्रेणातस्य मंजुला बिल्लव नामधेयस्य तरुणा नक्षत्रेणातस्य चंद्रकला नाम्न्याः रेवती नक्षत्रेणाताजः कुमार नामधेयस्य आर्द्रा नक्षत्रेणातस्य रश्मि नाम्न्याः चित्ता नक्षत्रेणाताजः अरुणा नाम्न्याः आश्लेषा नक्षत्रेणाताजः प्रज्ञा नाम्न्याः शतभिषा नक्षत्रेणाताजः तथा मंजुनाथ नाम्न्याः भरणी नक्षत्रेणाताजः रुद्रगौड हूपाटिल नामधेयस्य स्वाति नक्षत्रेणातस्य रवीन्द्र नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य राहुल नामधेयस्य मृगशिरा नक्षत्रेणातस्य विश्वनाथ नामधेयस्य रोहिणी नक्षत्रेणातस्य अक्षता हिरगण्णदवर नामधेयस्य अनुराधा नक्षत्रेणातस्य आनंद नामधेयस्य स्वाति नक्षत्रेणातस्य मोहना नामधेयस्य पूर्वाफल्गुनी नक्षत्रेणातस्य नागराज नायक नामधेयस्य चित्ता नक्षत्रेणातस्य श्रीलक्ष्मी नाम्न्याः रेवती नक्षत्रेणाताजः भाग्यमोहन नामधेय नाम्न्याः मूला नक्षत्रेणातस्य विश्वनाथ नामधेयस्य भरणी नक्षत्रेणातस्य विनोद
बिळबल गिडतनामधेयस्य रोहिणीनक्षत्रेणास्य अरुणहिरेमठनामधेयस्य धनिष्ठानक्षत्रेणास्य परेम रविराजनामधेयस्य धनिष्ठानक्षत्रेणास्य गंगाधरनामधेयस्य धनिष्ठानक्षत्रेणास्य मुद्राजनामधेयस्य वृषणानक्षत्रेणास्य लक्ष्मणकुमारनामधेयस्य भरणीनक्षत्रेणास्य राजेन्द्र दानिगुण्डनामधेयस्य श्रवणानक्षत्रेणास्य मुरलीनामधेयस्य पुराभृकुनीनक्षत्रेणास्य शोभानाम्न्याः स्थानक्षत्रेणाताजः भरतनामधेयस्य मूलानक्षत्रेणास्य प्रणवनामधेयस्य श्रवणानक्षत्रेणास्य गणेशनामधेयस्य स्थानक्षत्रेणास्य उषा हरीशनामधेयनाम्न्याः अनुराधानक्षत्रेणाताजः तेजसनामधेयस्य अनुराधानक्षत्रेणास्य पार्वती अम्माजीनाम्न्याः चित्तानक्षत्रेणाताजः आनन्दनामधेयस्य कृत्तिकानक्षत्रेणास्य नागेगौडनामधेयस्य अनुराधानक्षत्रेणास्य श्रीनिवासनामधेयस्य चित्तानक्षत्रेणास्य नितिननामधेयस्य मृगधरानक्षत्रेणास्य हरीशनामधेयस्य पुनःसोनक्षत्रेणास्य सूरज स्वातिनक्षत्रेणास्य लीलावतीनाम्न्याः भरणीनक्षत्रेणाताजः यशवन्तकुमारनामधेयस्य ज्येष्ठानक्षत्रेणास्य भरतनामधेयस्य कृत्तिकानक्षत्रेणास्य जगदीशनामधेयस्य हस्तानक्षत्रेणास्य अनिलकुमारनामधेयस्य श्रीनक्षत्रेणास्य चित्रानाम्न्याः पुष्पानाम्न्याः हस्तानक्षत्रेणाताजः सङ्गीतानाम्न्याः पुनर्वसुनक्षत्रेणाताजः हर्षितनामधेयस्य आर्द्रानक्षत्रेणास्य रञ्जननामधेयस्य चित्तानक्षत्रेणास्य किरणकुमारनामधेयस्य रोहिणीनक्षत्रेणास्य यतीशकुमारनामधेयस्य ज्येष्ठानक्षत्रेणास्य बलरामनामधेयस्य बुलानक्षत्रेणास्य देवराजनामधेयस्य वृषणानक्षत्रेणास्य रक्षितरामनामधेयस्य हस्तानक्षत्रेणास्य सुरेशनामधेयस्य श्रवणानक्षत्रेणास्य नवीनकुमारनामधेयस्य अनुराधानक्षत्रेणास्य रघुनामधेयस्य स्वातिनक्षत्रेणास्य शिवुनामधेयस्य उत्तराषाढनक्षत्रेणास्य सुमा महान्तेश बिल्लतनामधेयस्य उत्तराफल्गुनीनक्षत्रेणास्य वाणी सन्तोष चालयीनामधेयस्य अनुराधानक्षत्रेणास्य जयन्तकुमारनामधेयस्य उत्तराषाढनक्षत्रेणास्य कनकलक्ष्मीनाम्न्याः पुष्यानक्षत्रेणाताजः दिव्यानाम्न्याः पूर्वाभाद्रानक्षत्रेणाताजः विन्यासप्रभुनामधेयस्य कृत्तिकानक्षत्रेणास्य अनामिकानाम्न्याः कृत्तिकानक्षत्रेणास्य नागेन्द्रनामधेयस्य ज्येष्ठानक्षत्रेणास्य मञ्जुलानाम्न्याः मृगशिरानक्षत्रेणातस्य श्रीनाथनामधेयस्य उत्तराभाद्रानक्षत्रेणास्य यशोदा रविचन्द्रमहीशनामधेयस्य स्वातिनक्षत्रेणास्य वेङ्कटेशनामधेयस्य श्रीनक्षत्रेणास्य रेणुका नाम्न्याः स्वातिनक्षत्रेणातस्य होदिक्षनामधेयस्य विश्वासनामधेयस्य पुष्यानक्षत्रेणातस्य नारायणगुरुराज उडुपनामधेयस्य मघानक्षत्रेणातस्य दर्शिनी हरीशनाम्न्याः उत्तराभाद्रानक्षत्रेणाताजः दैविकगानौ भारतनामधेयस्य पूर्वाभाद्रानक्षत्रेणातस्य उदयकुमारनामधेयस्य कृत्तिकानक्षत्रेणातस्य सुनीलनामधेयस्य शतभिषानक्षत्रेणातस्य हेममालानाम्न्याः पुष्यानक्षत्रेणाताजः सुवर्णरामचन्द्रहेगडेनामधेयस्य उत्तराफल्गुनीनक्षत्रेणातस्य नवीनकुमारनामधेयस्य अनुराधानक्षत्रेणातस्य नागराजनामधेयस्य आर्द्रानक्षत्रेणातस्य राजगुरुनामधेयस्य चित्तानक्षत्रेणातस्य कुमारनामधेयस्य शतभिषानक्षत्रेणातस्य रविनामधेयस्य स्वातिनक्षत्रेणातस्य बसवराजनामधेयस्य मूलानक्षत्रेणातस्य चन्द्रिका वयदिनामधेयस्य अश्विनीनक्षत्रेणातस्य भरतकुमारनामधेयस्य पूर्वाषाढानक्षत्रेणातस्य नभूनाम्न्याः कृत्तिकानक्षत्रेणाताजः सुनीलकुमारनामधेयस्य शतभिषानक्षत्रेणाताजः तस्य जानवीनाम्न्याः उत्तराषाढानक्षत्रेणाताजः निवेदिता हुदलिनामधेयनाम्न्याः भरणीनक्षत्रेणाताजः प्रभुलिङ्गप्पनामधेयस्य हस्तानक्षत्रेणातस्य चैत्रानाम्न्याः रेवतीनक्षत्रेणाताजः मालतेश वज्रुरायकरनामधेयस्य कृत्तिकानक्षत्रेणातस्य निर्मलानाम्न्याः अनुराधानक्षत्रेणाताजः रवीन्द्रकेनामधेयस्य पुष्यानक्षत्रेणातस्य गिरीशनामधेयस्य धनिष्ठानक्षत्रेणातस्य अमे वेङ्कटरमणनामधेयस्य कृत्तिकानक्षत्रे मृगशिरानक्षत्रेणातस्य प्रकाशकिञ्चप्पनामधेयस्य भरणीनक्षत्रेणातस्य मल्लप्पगुरिनामधेयस्य भरणीनक्षत्रेणातस्य योजितनामधेयस्य मूलानक्षत्रे यातस्य कुसुमा रमेशनामधेयस्य आर्द्रानक्षत्रेणातस्य महेशनामधेयस्य भरणीनक्षत्रेणातस्य गंगाधरय्य जडिमठनामधेयस्य दृष्टानक्षत्रेणातस्य अन्वगणनामधेयस्य श्रवणानक्षत्रेणातस्य गणवसी दत्तात्रेयहेगडेनामधेयस्य उत्तराफल्गुनीनक्षत्रेणातस्य नेताजी मोहितेनाम्न्याः अनुराधानक्षत्रेणाताजः प्रसादनामधेयस्य उत्तराभाद्रानक्षत्रेणातस्य रचननामधेयस्य शरत्नामधेयस्य हस्तानक्षत्रेणातस्य सवितानाम्न्याः पुष्यानक्षत्रेणाताजः श्रीकान्तनामधेयस्य श्रीनक्षत्रेणातस्य रुचित अभिलाषनामधेयस्य हस्तानक्षत्रेणातस्य गानवीर अजेन्द्रनामधेयस्य उत्तराषाढानक्षत्रेणातस्य कार्तिकनामधेयस्य रोहिणीनक्षत्रेणातस्य ज्योतिनाम्न्याः आश्लेषानक्षत्रेणाताजः रविराजनामधेयस्य ज्येष्ठानक्षत्रेणाताजः वीरेश शरणय्य हिरेमठनामधेयस्य अनुराधानक्षत्रेणातस्य मञ्जुप्रसादनामधेयस्य मघानक्षत्रेणातस्य रविनामधेयस्य हस्तानक्षत्रेणातस्य प्रवीणनामधेयस्य आर्द्रानक्षत्रेणातस्य श्यामनामधेयस्य अशविषानक्षत्रेणातस्य भूमिकानाम्न्याः पूर्वाभाद्रानक्षत्रेणाताजः तिप्पेरुद्रप्पनामधेयस्य हस्तानक्षत्रेणातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यारोग्य धर्मार्थमोक्षाख्यं समस्तमेव
देवानां अस्मिन् जन्मने पूर्वजन्मने जन्मदिव्यां परेषिता अंतहीन सत्य मांसादि निषिद्ध भक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकर्ण निमित्तानां महापातकानां अतिपातकानां उपपातकानां स्वपातकानां संकलीकरणानां मलिनीकरणानां पात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्तकानां जागृतः सकृत्कृतानाम् अज्ञानतश्चाभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपरोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशय फलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्रौषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनिततापत्रे निवृत्त्यर्थं गृहे वसदां द्विपदां चतुष्पदां च तीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्य तेजो लक्ष्म्यादि सकल संपत्समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री बसवेश्वर पूर्णानुग्रह पूर्ण प्रसार सिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थं श्री बसवेश्वर सन्निधौ अतिरुद्र महाजाग महाप्रायश्चित्त मंगल शिवाराधनं च करिष्ये अक्षरकोटि जपयज्ञाराधनं कर्म करिष्ये इदानीं शिवाराधनं च करिष्ये निर्विघ्नेन परिसमाप्त्यर्थं गणपतिस्मरणं कुर्यात् ओम भद्रं कर्णे विष्णुजामदेवाः भद्रं पश्येमाक्षभिर्जलत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदाजुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्तिः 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 नमो प्रातपरजय नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराजैकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः महागणपतये नमः प्रार्थनां समर्पयामि ओम नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिञ्जराय ऋषीमते पथीनां पतये नमो नमो वक्रशानविद्यादिनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ति जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूताजाहञ्जाजवनानां पतये नमो नमो दोषिताजस्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजातकक्षाणां पतये नमो नमो भुवन्तये मार्गस्यादेशरीणां पतये नमो नमः उच्चैर्घोषाजाक्रन्दजते पत्नीनां पतये नमो नमः कृष्णवीताजुधावतेष्टनां पतये नमः नमः सहमानादिर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाज निषङ्गिणे स्वेदानां पतये नमो नमः निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चतयस्ताजूनां पतये नमो नमो निषङ्गिणे परिचरायारण्यातां पतये नमो नमः श्रीकाविभ्यो जिगागुंसद्भ्यो पुष्कतां पतये नमो नमो शिवद्भ्यो नक्षत्रजन्तानां पतये नमो नमः उष्णीषणे गिरिचराय कुलञ्चानां पतये नमो नमः इषवद्भ्यो तन्माभिभ्यस्तवो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमो स्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्चिदानेभ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यस्वामदिभ्यस्तवो नमो नमः अश्वेभ्योऽष्टपदिभ्यस्तवो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यस्तवो नमो नमः उगणाभ्यस्तगुंसेभ्यस्तवो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यस्तवो नमो नमो ज्ञातेभ्यो ज्ञातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्योऽर्थेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानिभ्यस्तवो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षभ्यो रथकारेभ्यश्च
वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो इषादेभ्यश्च वो नमः ईशोकृभ्यो धन्मकृभ्यश्च वो नमः मृगजुभ्यश्च निभ्यश्च वो नमः पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीषुष्टमाय च सुमते च नमो क्रस्वाय च वामनाय च नमो बृहदे च ऋषीयुषे च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशवेदादिनाय च नमः शीघ्रयाय च शीभ्याय च नमः ऊर्जाय च नमस्कुञ्जाय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठारतकनिष्ठारत नमः पूर्वराजतापरजात नमो मध्यमानतापकल्पारत नमो जघन्यारत बुद्धियारत नमः सौभ्यारत प्रतिहर्यारत नमो यारत क्षेम्यारत नमः उर्वर्यारत खल्यारत नमः श्लोक्यारतावसान्यारत नमो ज्ञारत कक्षारत नमः श्रवारत प्रतिश्रवारत नमः आशुषेणारत आसुरथारत नमः शूरारतावभिन्दते नमो ब्रह्मिणे तव रोथिने नमो बिल्मिने तकवदिने नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हन्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे ते सुभते च नमस्तीक्ष्णे च वेदाय च नमः स्वायुधाय च सुगन्धने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च नमो वाच्याय च तेष्टियाय च नमो वास्तव्याय च वास्तुवाय च सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च चन्द्राय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हंत्रे च हनीसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च भजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च आद्याय च नमः शिष्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नम हिरण्याय प्रपथ्याय नमः किंशलाय दक्षिणाय नमः कवर्तने पुलस्तये च नमो गोष्ठ्याय गृह्याय नमस्तल्प्याय गेह्याय नमः काट्याय गह्वरेष्ठाय नमो हृदयाय वेष्ठ्याय नमः पागं सुव्याय रजस्याय नमः शुष्क्याय हरित्याय नमो लोप्याय लोप्याय नमः ऊर्व्याय सोर्व्याय नमः कल्याय वर्णहृद्याय नमोपकुर्माणाय विघ्नते नमः आखिदते प्रक्षिदते नमो गिरिकेभ्यो देवानामृतदेभ्यो नमो क्षीणकेभ्यो नमो जन्मत्केभ्यो नम आनिभतेभ्यो नम आनिवत्केभ्यः ओम शांति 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 ओम सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृतिं सहस्राणि सहस्रशोजे रुद्रारिभूम्यां तेषाकं सहस्रजोतनेव धन्वारिम्बसि ओम भूर्भुवस्वरों साम्प्रदाशिवरुद्रार्वः आवाहयामि आवाहित साम्प्रदाशिवरुद्रार्वः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ओम नमो भगवते रुद्राय हरिः ओम नमस्ते रुद्रमञ्जव उरोषधे नमः नमस्ते धन्वने बाहुभ्यां हृदये नमः यात इषु शिवतमाशिवं बभूवते तनोः शिवाचरव्याजातवतजानो रुद्रमणजा याते रुद्रशिवा तनोरघोरापापकाशिनी तजानस्तरवाशन्तवजा गृहन्ताभिजाकषीः यामिषुं गृहन्तहस्तेव पुरुषस्तवे शिवाङ्गरित्रदां कुर्माहिकुं जयेः पुरुषं जगत् शिवेन वचसा त्वा गिरीशाच्छावदामसि यथा नः सर्वविद्यकरयक्ष्मकुं सुमनासत अध्यभोतदधिवक्ता प्रथमो दैव्योऽभिषेक धेयश्च सर्वान् भजन् सर्वा अष्टनाथधान्यः असौ यस्ताम्रो अरुण उत बभ्रसुमङ्गलः ये देवागं रुद्राभितो दिक्षिषिताः सहस्रशो वैशाखं भेडजीमहे असौ यो वदत्पदनीलग्रीवो विलोकितः उतैनं गोपादृन्नवृन्नुपहार्यः उतैनं विश्वाभूतार्धष्टोळयादिनः नमो अस्तु नीलग्रीवाय साक्षात् विषुते अथो ये अस्तिरत्वारोहन्तेभ्यो करन्नवः प्रमुञ्च धन्वनस्तु जौरार्तजोर्यां याश्च ते हस्तैषवः पराता भगवोपप अवतत्यथनिस्तकुं सहस्राक्षरते निशीर्यशल्यानां मुखाशिवो न स्वनाभव विद्यं ततस्तपत्तिनोपशल्यो बाणवागुमुता अनेकन्मुस्ते धम आपुरस्त्रिशङ्गते यातेः धर्मेषुष्टमहस्ते बभूरेतनोः तदास्मान् विश्वतस्तमलक्ष्मणा परिभुजा नमस्ते स्वायुधाजानातदाय विष्णवे उभाभ्यां तदेर्वो बाहुभ्यां तव धन्वने परिते तन्तनो हेतिरस्मान् मृणक्तो विश्वतः
अथो य इषुधिस्तभारेऽस्मिन्निधेहितं शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनाञ्जे दिशाञ्जप्रते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां प्रते नमो नमः स्वस्मिञ्जराय ऋषीपते पथीनां प्रते नमो नमो बभ्रोजाय विव्याधनेन्द्राणां प्रते नमो नमो हरिकेशायोपवीतने पुष्टानां प्रते नमो नमो भवस्य हेत्ते जगतां प्रते नमो नमो रुद्राय तथा विने क्षेत्राणां प्रते नमो नमः सूतायाहञ्जाय वनानां पतये नमो नमो रोहिताय स्थपरजय वृक्षाणां प्रते नमो नमो मन्त्रिणे वाणिजालकक्षाणां प्रते नमो नमो भवन्तजे वारिवस्कृताजौषधीनां प्रते नमो नमः उच्चैर्घोषाय क्रन्ददेवतीनां प्रते नमो नमः सविताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनः व्याधिनीनां प्रते नमो नमः ककुभाय निषङ्गिणे स्तेनानां प्रते नमो नमो निषङ्गिण ईश्वरपते सत्तनानां प्रते नमो नमो वञ्चते परिवञ्चते स्ताजूनां प्रते नमो नमो निचेरवे परिचराजारण्यानां प्रते नमो नमः स्वकादिभ्यो जिहागं भद्भ्यो मुक्तां प्रते नमो नमो सुभद्भ्यो नक्तञ्जलद्भद्रकन्तानां प्रते नमो नमः उष्णीषणे गजनालकुलञ्चानां प्रते नमो नमः ईशुभद्भ्यो धन्माविभ्यस्तवो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमो स्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्चरानेभ्यस्तवो नमो नमः सुभद्भ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यस्तभावृभ्यस्तवो नमो नमो अश्वेभ्योऽश्वपतिभ्यस्तवो नमः नमः व्याधिनेभ्यो विद्धिन्तेभ्यस्तवो नमो नमः उगणाभ्यस्तकंसेभ्यस्तवो नमो नमः गच्छेभ्यो गच्छपतिभ्यस्तवो नमो नमः व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यस्तवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमस्तेनाभ्यस्तेनादिभ्यस्तवो नमो नमः क्षत्रभ्यस्सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तवो नमो नमः ईशोकृभ्यो धन्मकृभ्यस्तवो नमो नमः मृगजभ्यस्त्वनिभ्यश्च वो नमो नमस्तभ्यस्तपदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेदाय च नमः सहस्राक्षाय च शतधन्वने च नमो गृहाय च विष्टाय च नमो विष्टमाय च शमधे च नमो अक्षस्वाय च वामराय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजराय च नमः शीघ्रजाय च श्रीभ्याय च नमः ऊर्जाय च दावस्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च अपकल्पाय च नमो दशन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च नामधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्रयणाय च आश्रुताय च नमः शूराय च दावभिन्दते च नमो वर्मिणे च परोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च दाहन्याय च नमो दुष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निष्णे च शुष्मते च नमस्तीक्ष्णे च वेदागुणे च नमः स्वायुधाय च सुसन्वने च नमः सत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च दावत्याय च नमो वर्षाय च दावर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च दात्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमस्तोमाय च रुद्राय च नमस्ताम्राय च दारुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च कूल्याय च नमः कार्याय च भार्याय च नमः पुत्रनाय च गोत्रणाय च नमः आदार्याय च आद्याय च नमः शुक्याय च सैन्याय च नमः चिकित्साय च प्रवाह्याय च नम इरण्याय च प्रबध्याय च नमः किंशराय च दक्षिणाय च नमः कपद्ने च पुनस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तुत्याय च गेष्ट्याय च नमः कात्याय च गस्वरेष्ठाय च नमो औषधय्याय च निवेष्ठ्याय च नमः स्वागं हृद्याय च रजस्याय च नमः शुक्याय च हर्त्याय च नमो लोप्याय च चौरप्याय च नमः ऊर्व्याय च सौर्याय च नमः प्रण्याय च पण्डहत्याय च नमो भगवानाय च विघ्नते च नमः आखिरते च प्रखिरते च नमो किरिकेभ्यो देवानागं हृदयेभ्यो
नमो विक्षीणकेभ्यो नमो चिन्मत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धरपरे दृग्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मारोपो येषां किञ्चनाभवते या ते रुद्रशिवातुरो शिवा विश्वाह भेषति शिवा रुद्रस्य भेषति तदा रुद्रजीवते इमागुं रुद्राय तपसे कृतने क्षरद्वीराज प्रभरामहे मतिं यथा नश्यमसद्युगले तत्रे विष्णुं पुष्टङ्ग्रामे अस्मिन्नापुरं मृडानो रुद्रोदमोभयस्पृशक्षेद्वीराज नमसा विधेमते यच्छन्दजोष्टमरुराजते पिता ततस्यामतवर्द्रप्रणीतौ मानो महान्तभूतमानो अर्धकं मानो क्षन्दभूतमानुक्षितं मानो वधेस्पितरं वोतमातरं प्रजावान् सर्वोर्द्ररीरिणः मानस्तोकेतन जयमान आजुषि मानो गोषुमानोश्वे सुरीरिणः वीरान्मानो रुद्रभावितो वधेर्हस्कन्दोर्वसा विधेमते आरात्ते गोघ्नपदपूर्वघ्ने क्षितद्वीराज सन्तमस्मेते अस्तु रक्षाचलो अधिजदेव प्रोक्ष्यथा जनशर्मच्छद्विरः आह सुहि श्रुतङ्गर्पसञ्जुवानं मृगन्नधीमवस्तुमग्नं मृडाचरित्रेर्ग्रस्तमानो अन्यन्ते स्पनिवपन्दुसेनाः परिणो रुद्रस्य हेतर्वृणक्तपरिप्रेषस्य धर्मदिरखाजोः अवस्थिरामगवद्भस्तनश्वमेद्भस्तोकाय धनजाय मृडया मीढुष्टवशिवतमशिवो न स्मरा भव परमे मुख्याजुसन्धिसाय कर्तुम्बदान आतर्पिनाकं बिभ्रताकहि विकिरीटविलोहित नमस्ते स्वभगवः यास्ते सहस्रकं हेतजोऽन्यवस्पन्यवबन्धुताः सहस्राणि सहस्रता वाकुवोस्तव हेतजः तासामीशानो भगवः पराधीनावखाकृति सहस्राणि सहस्रशोजे रुद्रारि भूम्यां तेषाकुं सहस्रयोजने वधन्वार्मसि अस्मिन् महत्तिरणवे अन्तरिक्षे भवाधि नीलग्रीवाशदिगन्धा श्रवाधः क्षमातराः नीलग्रीवाशदिगन्धादिवगं रुद्रा उपश्रिताः ये वृक्षेषु नीलग्रीवाविलोहिताः ये भूतानामधिपरजो विशिखासक्कवर्तिनः ये अन्येषु विद्यन्ति पात्रेषु रोदनान् ये पथां प्रतिरक्षत ऐनप्रदाजिनः ये तीर्थानि प्रदरन्धभिगावन्तो निषङ्गिणः य एतावन्तश्च भूजागं सप्तदिशो रुद्राविलस्थिरे तेषागं सहस्रजोने वधन्वार्मसि नमो रुद्रेभ्यो जय पृथिव्याञ्जेन्दरिक्षे जय जय सामन्वातो वर्षविषवस्तेभ्यो दशप्रातेर्दशदक्षिणा दशप्रतीतीर्थो देतीर्थोर्द्वास्तेभ्यो नमस्तेनो वृतेन्दुतेजं विष्णो यश्च नो द्वेष्टितं भोजम्भेरसामि हर नमः पार्वती हृदये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकविप्रबन्धनान् मृत्योर्मुखीयमावृतात् ये ते सहस्रवजितं पाशामृत्यो वर्त्याजहन्तवे तान यज्ञस्य मादकासुरपाणविजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवो महाभिषेकस्नानं समर्पयामि युवं वस्त्राणि पीवसावसाथेजवोरच्छिद्रामन्दवोसर्गाः अमादिकृतव्रतानि विश्वारुतेन मित्रावरुणाशतेथे वस्त्रयुग्मं समर्पयामि ओं यज्ञोपवीतं परमं पवित्रं प्रतापतेर्यत्सहरं पुरस्तात् आयुष्यमग्नं वदमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थे पुष्पाक्षतां समर्पयामि गन्धद्वारान्गुरादृशानित्यपुष्टाङ्गरीष्णीम् ईश्वरीं सर्वभूतानां तामिहोपदेश्यं गन्धान्धारयामि अर्चित प्रार्चित प्रियमेधासो अर्चितार्चन्दपुत्रिका उतवर्णधिष्णश्चित अक्षरां समर्पयामि आजनेति प्राणिदूर्वारोहन्तु पुष्पणेः सदाष्टपुण्डरीकाणि पुत्रस्य गृहा इवे पुष्पाणि च समर्पयामि नवपूजां करिष्ये ॐ वामा जिन्मा ज्येष्ठा जिन्मा रौद्री नमः काली नमः कलवेकलनी नमः बलवेकलनी नमः बलप्रभतन्ये मनोन्मन्ये नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं समर्पयामि स्वात्मसमस्तवचं शुद्धं त्वामुद्या परमेश्वर अरण्याभिवहव्याशं मूर्त्यावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहन सपरिवार सर्वालंकार श्री साम्राजमूर्त्रैरवं भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव निहितो भव निरुद्धो भव भवन्दितो भव मृतीक्ष्णो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्वासान्निध्यं कुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवऋषे पङ्क्तिश्चन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगभयवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सर्वसिद्धनयो व्याघ्रजन्मात्मवासाः ध्येजो मुक्ता परागामृतर्सकलिता त्रिप्रभः पञ्चवक्त्रः त्रिक्षः कोटिरकोटिघटिततुहिनरोच्चिष्कलोत्तुङ्गमौलिः लं पृथिव्यात्मनेर्मगन्धं प्यामि आकाशात्मनेर्म पुष्पं प्यामि वायुवात्मनेर्म धूपं प्यामि ठममृतात्मनेर्म नैवेद्यं प्यामि संसोमात्मनेर्म ताम्बूलं समर्पयामि गन्धारि पञ्चोपचारैः सम्पूज्य सकलाराधनैः स्वर्चितमस्तु
द्वादशनामपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासते नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्तन्नगन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साध्यन्द्रवत्संयुक्तं बन्धेना जोडितं मया दीपं ग्रहाणदेवेशा त्रैलोक्यविरापः दीपं दर्शयामि महागणाधीश्वराश्रीदामोत्रे महानैवेद्यार्थ विश्वामित्र ऋषिः गायत्री छन्दसविधा देवता तत्सवितुर्वरेण्यमृगो देवश्रीमहेति योजोर्प्रोदयातठम् अमृते भव सत्यं त्वर्थेन परिषिञ्चामि साम्बसदाशमूर्तये नमः महागणाधीश्वरार्महानैवेद्यार्थिरम् अलिहेर्खण्डं च कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्रवसे स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षितां मध्ये मध्यमृतवाद्यं समर्पयामि साम्बसदाशमूर्तये नमः समर्पितनालिखेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तमङ्गलनीराजने विनियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वभां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो नमः प्राणाय नमः सर्वगणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवसनाय नमः सर्वभूतगणाय नमो ब्रह्मणाय नमः ओम पूर्णं नभ्यो सारीते एकधा ब्रह्मणोदभरते एकथैव रुदमानः ईश्वरश्चक्षुरुदविष्णुरोमसा ईश्वरोहत्तरुदविष्णुरस्ताद मोहभ्यान्दवरिदं वरत्ते विद्यावापसरि धनजं देवैकः अङ्ग्रहण्येश्चार्यते रामसाकं चन्द्रं समेति द्वादशारत्ने समावति द्वादशनाथाः इन्द्रमेवावरुन्धे इन्द्रियोदे उर्वैन्द्राः चित्रानक्षत्रं भवति चित्रं वा पुरुषमेधसमर्थै हे राजा प्रणोदनं देवो महस्तिः भवन्तं यश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं साम्राजमूर्ते नमः महाज्ञानीश्वरः वेदोक्तकर्पूर मङ्गलनीराजदीपं दर्शयामि रक्षां धारयामि ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीरसादनं श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतरे तस्याजः परः स महेश्वरः साम्बसदाशिवमूर्तये महागणाधीश्वराय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि सम्भान्तर्गतानि जातानि तानि विनश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्मात्मं पापात् पापसम्भवात् राहि मां कृपयादेव शरणागतवत्सला प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासते नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूर्णप्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्याचरावोक्त्या पूजादिक्रियादिषु
न्यूनं सम्पूर्णतां यासत्यो वन्दे तपच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नभुक्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुतरेण शिष्टा यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा रसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेजमारोग्यं देहि मे परमेश्वरः ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थावदानिशकंसि षद्विश्वे देवासु उक्तमाचः पृथिवीमातर्मामाखिकंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरोनुवदन्तु ॐ शान्तिः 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 हरिः ॐ